आनुवंशिकता कथयति वेंकटरमण भट्टः। ತಂದೆಯಂತೆ ಮಗ ತಾಯಿಯಂತೆ ಮಗಳು ಅನ್ನೋದೊಂದು ಗಾದೆ ಕನ್ನಡದಲ್ಲಿ। ಆದರೆ ಲೋಕದಲ್ಲಿ ಕಂಡುಬರುವುದೇನು ಅಂದ್ರೆ ತುಂಬಾ ವಿದ್ವಾಂಸನಾದವನಿಗೆ ದಡ್ಡನಾದ ಒಬ್ಬ ಪುತ್ರ ಹುಟ್ಟುತ್ತಾನೆ ಅಥವಾ ದಡ್ಡನಾದ ಒಬ್ಬ ತಂದೆಗೆ ಬುದ್ಧಿವಂತನಾದ ಮಗ ಹುಟ್ಟಬಹುದು। ಇದು ಯಾಕೆ ಹೀಗೆ ವಿಪರೀತವಾಗಿರುತ್ತೆ ವಿಪರೀತವಾಗಿರುವ ಸಾಧ್ಯತೆ ಇದೆ ಅನ್ನೋದನ್ನ ಇತ್ತೀಚಿನ ವಿಜ್ಞಾನಿಗಳು ಕಂಡುಹಿಡಿದರು। ಆದರೆ ಬಹು ವರ್ಷಗಳ ಹಿಂದೆಯೇ ಭವಭೂತಿ ತನ್ನ ಉತ್ತರರಾಮಚರಿತ ನಾಟಕದಲ್ಲಿ ಒಂದು ಶ್ಲೋಕದಲ್ಲಿ ಹೇಳ್ತಾನೆ ಇದಕ್ಕೆ ಕಾರಣವನ್ನ ಅದನ್ನ ಒಂದು ಸ್ವಲ್ಪ ವಿವರಿಸುತ್ತೇನೆ। ಅಸ್ತಿ ಕಶ್ಚನ ನಿಯಮಃ ಕಾರಣಗುಣ ಕಾರ್ಯ ಸಂಕ್ರಾಮಂತಿ ಯಥಾ ಗಂಧವತ್ವಾದಯಃ ಪೃಥ್ವೀ ಗುಣಾಃ ತತ್ ಕಾರ್ಯೇಷು ಕುಡ್ಯಾದಿ ಸಂಕ್ರಾಮಂತಿ ಪರಂ पित्रोः गुणाः बुद्धिमत्वादिजः पुत्रेण संक्रामन्ति इत्यत्र नास्ति निश्चय। यथा केषाञ्चन विदुषां पुत्राः पण्डिताः भवन्ति केचन केचन पण्डितपुत्राः केवलम्। अतः कारणस्य एते एव गुणाः कार्ये संक्रामन्ति एते न संक्रामन्ति इत्यत्र नियामकन्तिम् इति प्राप्ते तत्र साहाय्यमाचरति भवभूतेः उत्तररामचरितस्य द्वितीयान्तस्थः अयं श्लोकः। वितरति गुरुप्राज्ञे विद्यां यथैव तथा जडे न खलु तजोर्ज्ञाने शक्तिं करोत्यपहन्ति वा भवति हि पुनर्भूयां भेदः फलं प्रति तद्यथा प्रभवति श्रुतिर्बिम्बग्राहे मणिर्न मृतादयः। गुरुः प्राज्ञे विद्यां यथा वितरति तथैव जडेऽपि वितरति। तयोः प्राज्ञजडयोः प्राज्ञस्य ज्ञाने शक्तिं न करोति जडस्य ज्ञानेपि शक्तिं न खलु अपहन्ति। तथापि कश्चन विद्यावान् भवति कश्चन विद्यालयं यथा आगच्छति तथैव निर्गच्छति किमपि नाधीते। एवं फलं प्रति भूयान् भेदः भवति दृश्यते च। तत्र कारणं दृष्टान्तेन स्पष्टयति कविः। शुचिः मणिः बिंबग्राहे समर्थो भवति मृदादयः समर्थाः न भवन्ति। अत्र दृष्टान्ते मणौ मृदिवा गन्धवत्वं समानम् परं पृथ्वीविकारस्य मणेः प्रतिबिम्बग्रहणसामर्थ्यम् अस्ति। पृथ्वीविकारस्यैव मृदः कुड्यादेर्व प्रतिबिम्बग्रहणसामर्थ्यं नास्ति। यतोहि मणेः प्रतिबिम्बग्रहणसामर्थ्यम् अर्जितम् मृदः प्रतिबिम्बग्रहणसामर्थ्याभावः आनुवंशिकः। तथापि अस्वच्छद्रव्याणां कुड्यादीनामपि स्वच्छद्रव्याणां जलादीनां संयोगेन प्रतिबिम्बग्रहणशक्तिः अर्ज्यते। यथा पितुः बुद्धिमत्वादयो गुणाः आनुवंशिकरूपेण नागच्छन्ति चेदपि स्वपरिश्रमेण अर्जयितुं शक्यन्ते। इत्थञ्च पितुः पैतृकाः ये गुणदोषाः ते पुत्रेऽपि सङ्क्रामन्ति ये च स्वार्जिताः गुणदोषाः पुत्रे न संक्रामन्ति इति सूचितं भवभूत्या। आधुनिक विज्ञानिगळु याव गुणगळु मगनिगे बरबहुदु याव गुणगळु बरल्ल अन्नोदन्न प्रयोगद मूलक कंडुकोंडरु। वीर्मान एन्नुव विज्ञानि इलिगळ मेले प्रयोग माडि आनुवंशिकवाद गुणगळु मात्र पुत्रल्लि बरुत्तवे अर्जितवाद गुणगळु ಬರಲ್ಲ ಅನ್ನೋದನ್ನ ಇಲಿಗಳ ಬಾಲವನ್ನ ಕತ್ತರಿಸುವ ಪ್ರಯೋಗದ ಮೂಲಕ ಜಗತ್ತಿಗೆ ಹೇಳು। ಇದನ್ನ ಭವಭೂತಿ ಹೇಗೆ ಮಣ್ಣಿಗೆ ಸ್ವಾಭಾವಿಕ ಗುಣವಲ್ಲದ ಪ್ರತಿಬಿಂಬ ಗ್ರಹಣ ಸಾಮರ್ಥ್ಯ ಅನ್ನೋದು ಅರ್ಜಿತವಾಗಿ ಮಣಿಯಲ್ಲಿ ಬರಬೇಕೋ ಹಾಗೆ ವಂಶಾನುಕ್ರಮದ ವಿವರಣೆಯನ್ನ ಅಷ್ಟು ಹಿಂದೆನೆ ಉತ್ತರರಾಮಚರಿತೆಯಲ್ಲಿ ಸೂಚಿಸಿದ್ದ ಅನ್ನೋದನ್ನ ಹೇಳಿ ಇಲ್ಲಿಗೆ ವಿರಮಿಸುತ್ತೇನೆ।